स्य धीमहि यो नः प्रचोदया स्वाहा ॐ भोर्भुवः स्वाहा तस्य पितुर्हिन्यम् देवस्य धीमहि ओ प्रचोदया स्वाहा इदम् सवित्रेयी तन्न

स्वस्तीत्या द्यावा पृथिवी सुचेतुना ॐ स्वस्तये वायुमुपप्रभामहे सोमं स्वस्ति भुवनस्य यस्पति बृहस्पतिम् सर्वधनं स्वस्तये स्वस्तय आदित्यासो भवन्तु नः ॐ विश्वे देवानो अद्या स्वस्तये वैश्वानरो वसुरग्नि स्वस्तये देवा अवन्तुर्भवा स्वस्तये स्वस्ति नो रुद्रः पाकुम्बस